भुजाश्लेषान्नित्यं पुरतमयितुः कण्टकपती तव ग्रीवादत्ते मुखकमलनाळ प्रियमियं स्वतः श्वेता कालागरु बहुल जम्बाल मालिना मृणालीलालित्यं वहति अजदो हारलतिकेरेकस्तेत्रो गतिगमकगीतैक निपुणे विभाग व्यानद प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविध मधुररागाकरभुवां त्रयाणां क्रमाणां स्थितिनियमति मानैव ते मृणाली मृद्वीनां तव भुजलतानां चतुर्तृणां चतुर्भिः सौन्दर्यं सरसि जपवः स्तौति वदनैः न केभ्यः सन्त्रस्यां प्रथममतनात् अन्तकरिपोः चतुर्णां शीर्षाणां सममभयहस्तर्पणदीय 71-75 मृणाली मृद्वी नकानामोद्योतैः